यस्य सङ्गते। श्रीमहाबृहस्पत्यै नमः। आवाहनम्। ॐ क्षीरोदकस्नानं समर्पयामि। ॐ दधिग्रावन्नो अकारशं जिष्णोरश्वस्य वाजिनः। सुरभिरामखाकरतृण आयुर्सितारिषतो दद्धागोपाय आवहन्ते वितन्वाना। कुर्वाणाक्षीरमात्मनः। दासागुंसि मम गावश्च। अन्नपाने च सर्वदा। मे श्रियमावह। लोमशां पशुभिः सुप्रतीकायुषन्ता। मयि मेधां मयि प्रजां मय्यग्निस्तेजो दधातु मयि भवि। महाकाली महालक्ष्मी महासरस्वत्यै नमः। नवरत्न खचित हेम सिंहासनं समर्पयामि। पूर्वां रथमध्यां हस्तिनाद प्रबोधिनी। श्रियं देवीमुपह्वये श्रीरमा देवी जुषता। अस्मै ज्ञानसुधार्णवदलेनापूर्यमात्रार्घ्यकौ। लत्तालं कुलपादपं। నాన్న నోట్ బుక్ తేలేదు, ఐప్యాడ్ తీసుకొస్తే పెన్సిల్ తో రాసుకోవాలి. నాన్న, ఇదే ఈ పెన్సిల్ పని చేయదు. నీకు నోట్ బుక్ కావాలి, స్లేట్ ఇదే రాయి, దీంతో రాయి. నీకు నోట్ బుక్ తర్వాత ఇస్తాను. Happy happy ରହିଗଲା ପୂଜା। ଚାଲ।